अथ एकोनशततमः सर्गः। रजन्यां तु प्रभातायां समानीय महामुनीन् गीयतामभिशङ्काभ्यां रामः पुत्राबुवाचः। ततः समुपविष्टेषु महर्षिषु महात्मसु भविष्यदुत्तरं काव्यम् जगतुस्तौ कुशीलवौ। प्रविष्टायां तु सीतायां भूतलं सत्यसंपदा तस्यावसाने यज्ञस्य रामः परमदुर्मनाः। अपश्यमानो वैदेहीं मेने शून्यमिदं जगत् शोकेन परमायस्तो न शान्तिं मनसागमत्। विसृज्य पार्थिवान् सर्वा नृक्षवानरराक्षसान् जनौघं विप्रमुख्यानां वित्तपूर्वं विसृज्य च। एवं समाप्य यज्ञं तु विधिवत् स तु राघव ततो विसृज्यतां सर्वान् रामो राजीवलोचनः। हृदि कृत्वा तदा सीता मयोध्यां प्रविवेशः इष्टयज्ञो नरपतिः पुत्रद्वयसमन्वितः। न सीतायाः परां भार्यां बभ्रे स रघुनन्दनः यज्ञे यज्ञे च पत्न्यर्थं जानकी काञ्चनी भवत्। दशवर्षसहस्राणि बाजिमेधानथाकरोत् बाजपेयान् दशगुणांस्तथा बहुसुवर्णकान्। अग्निष्टोमातिरात्राभ्यां गोसवैश्च महाधनैः ईजे क्रतुभिरन्यैश्च स श्रीमानाप्तदक्षिणैः। एवं सकालः सुमहान् राज्यस्थस्य महात्मनः धर्मे प्रयतमानस्य व्यतीयाद् राघवस्य च। ऋक्षवानररक्षांसि स्थिता रामस्य शासने अनुरञ्जन्ति राजानो यहन्यहनि राघवम्। काले वर्षति पर्जन्यः सुभिक्षं विमलादिशः हृष्टपुष्टजनाकीर्णं पुरं जनपदास्तथा। नाकाले म्रियते कश्चिन् न व्याधिः प्राणिनां तथा नानर्थो विद्यते कश्चिद् रामे राज्यं प्रशासति। अथ दीर्घस्य कालस्य राजमाता यशस्विनी पुत्रपौत्रैः परिवृता कालधर्ममुपागमत्। अन्वियाय सुमित्रा च कैकेयी च यशस्विनी धर्मं कृत्वा बहुविधं त्रिदिवे पर्यवस्थिता। सर्वाः प्रमुदिताः स्वर्गे राज्ञा दशरथेन च समागता महाभागाः सर्वधर्मं च लेभिरे। तासां रामो महादानं काले काले प्रयच्छति मातॄणामविशेषेण ब्राह्मणेषु तपस्विषु। पित्र्याणि ब्रह्मरत्नानि यज्ञान् परमदुस्तरान् चकार रामो धर्मात्मा पितॄन् देवान् विवर्धयन्। एवं वर्षसहस्राणि बहून्यथ ययुः सुखं यज्ञैर्बहुविधं धर्मम् वर्धयानस्य सर्वदा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे
एकोनशततमः सर्गः।